हरिः ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 33तमं दिनं पुनः एतानि सूत्राणि वयम् अग्रे पठिष्यामः। तत्र एकं विधिसूत्रं वयं स्वीकुर्मः। प्लुतप्रगृह्य अचिनित्यम् इति एकं विधिसूत्रं। तत्र पुनः उपसूत्राणि इमानि भवन्ति। आहत्य षट् उपसूत्राणि भवन्ति। दूरात् हुते च ईदूदे द्विवचनं प्रगृह्यम् अधसोमात् निपात एका जनात् ओत् सम्बुद्धौ शाकल्यस्येतावदार्शे। एवं षट् सूत्राणि उपसूत्राणि भवन्ति। अस्तु, इदानीम् अत्र तत्र प्रथमं विधिसूत्रं पश्यामः। अत्र अस्माभिः पूर्वमेव ज्ञातं, तत्र सर्वत्र विभाषा गोः इत्यस्मात् एव तत्र प्रकृतिभावः प्रवर्तते इति। इदानीं तत्र पुनः गो शब्दस्य कृते प्रकृतिभावनिमित्तानि अथवा नियमाः अत्र वयं दृष्टवन्तः। सर्वत्र विभाषा गोः अवङ्स्फोटायनस्य इन्द्रे च त्रीणि सूत्राणि गोशब्दस्य कृते प्रकृतिभावविधानार्थं भवन्ति। इदानीं प्लुतप्रगृह्य अचिनित्यम् इत्यनेन अन्यत्र कुत्र प्रकृतिभावः भवति इति ज्ञातुं शक्नुमः। तत्र प्लुतप्रगृह्य अचिनित्यम् एतत् सूत्रं पठामः। तत्र त्रीणि पदानि। प्लुतप्रगृह्याः इति प्रथमा बहुवचनम्, अचि इति सप्तमी एकवचनं, नित्यम् इति प्रथमा एकवचनान्तम्। अत्र पुनः अनुवृत्तिः भवति प्रकृत्यान्तः पादमव्यपरे इति इत्यस्मात् तत्र प्रकृत्या इति अनुवर्तते। अत्र संहितायाम् इति अधिकारः प्रवर्तते। अत्र विधिसूत्रम्, अतः प्लुतप्रगृह्याः अचिनित्यं प्रकृत्या। क्रमशः वयं पदार्थं पश्यामः। तत्र प्लुतप्रगृह्याः इत्यत्र प्लुतः इति तथा प्रगृह्यम् इति। अत्र प्लुतः इति संज्ञा, पुनः प्रगृह्यम् इत्यपि संज्ञा भवति। अत्र प्लुत इति शास्त्रीयसंज्ञा, तद्वदेव प्रगृह्यम् इत्यपि शास्त्रीयसंज्ञा भवति। पुनः अचि इति, अत्र अचि इति प्रत्याहारः, सर्वे स्वराः तत्र भवन्ति, तेन अचि परे इति अर्थः। पुनः नित्यं सर्वदा इति अर्थः। अत्र किम् उच्यते? अचि परे सर्वदा प्लुतसंज्ञकस्य तथा प्रगृह्यसंज्ञकस्य च प्रकृतिभावः नित्यं भवति। यदि प्लुतसंज्ञकस्य यदि यत्किमपि प्लुतसंज्ञकं शब्दरूपं भवति, तस्मात् परं यदि अच्वर्णः भवति, तदानीं तादृशः प्लुतसंज्ञकः शब्दः तत्र प्रकृतिभावेन भवति। इत्युक्ते तत्र सन्धिकार्यं नैव प्रवर्तते इति अर्थः। तद्वदेव यत्र प्रगृह्य संज्ञकात् परम् अच्वर्णः भवति, तदानीं प्रगृह्यसंज्ञकमपि प्रकृतिभावेन भवति इति अत्र अर्थः। So anywhere if you get pluta plus ach or pragruhyam plus ach, then the prakriti bhava happens for pluta and pragruhyam. That's what. So once यदि तत्र प्रकृति भावः भवति, तर्हि तत्र कोऽपि सन्धिः न प्रवर्तते, अत्र किमपि सन्धिकार्यं नैव प्रवर्तते इति उच्यते। इदानीम् अस्माभिः ज्ञातव्यं प्लुतो नाम कः तथा प्रगृह्यं नाम किम् इति। अत्र प्लुतः इति संज्ञा इति न ज्ञातम् अस्माभिः। अत्र ऊकालो हज्रस्वदीर्घप्लुतः इति सूत्रं, संज्ञाविधानं सूत्रं। तेन तत्र यत्र मात्रात्रयं वा तदधिककालः वा यस्य स्वरस्य भवति, सः स्वरः प्लुतः इति ज्ञायते। अतः अत्र किम् अस्माभिः ज्ञातं? कस्य प्लुतसंज्ञा भवति इति ज्ञातं। यत्र यत्र स्वरस्य मात्रात्रयं वा तदधिककालः वा भवति, तत्र सः स्वरः प्लुतः भवति इति अस्माभिः पूर्वमेव ज्ञातम्। इदानीं
कुत्र मात्रात्रयं वा तदधिककालः वा कुत्र भवति इति वयम् अग्रे पश्यामः. अवगम्यते. प्रथमं यत्र मात्रात्रयं भवति तत्र प्लुतः अथवा सः स्वरः प्लुतः इति ज्ञातम्. इदानीं कुत्र मात्रात्रयं भवति इति वयम् अग्रे पठिष्यामः. तत् प्रथमं. द्वितीयं प्रगृह्यं. प्रगृह्यम् इति संज्ञां वयम् एतावत्पर्यन्तं न पठितवन्तः. अतः नूतनतया तत्र संज्ञाविधायकानि सूत्राणि कानिचन सन्ति. तानि पठित्वा प्रगृह्य संज्ञाम् अवगच्छामः. इदानीं पृथक् संज्ञां पठामः. तत्र पृथक् संज्ञा कुत्र भवति इति दृष्टं, परन्तु कथं भवति अथवा केन नियमेन मात्रात्रयं भवति इति वयम् अग्रे पश्यामः. अत्र भाषायां कस्यापि शब्दस्य प्लुतस्वरः मूलरूपेण न भवति. यः कोऽपि शब्दः भवतु, शब्दे ह्रस्वः भवति, दीर्घः भवति, परन्तु प्लुतस्वरः नैव दृश्यते. तत्र शास्त्रे कैश्चन सूत्रैः प्लुतस्वरः विधीयते. अतः एतत् स्पष्टम् अवगन्तव्यं. भाषायां कुत्रापि प्लुतस्वरः मूलरूपेण न दृश्यते. प्रथमं शास्त्रे प्लुतस्वरः विधीयते इति ज्ञातव्यम्. तत्र कुत्र कुत्र प्लुतस्वरः शास्त्रेण विधीयते इति चेत् तत्र प्रायशः 27 सूत्राणि तत्र सन्ति. There are 27 sutras by which we get pluta swara. Existing swara gets translated into pluta swara. परन्तु अत्र लघुसिद्धान्तकौमुद्यां 27 सूत्राणि वयं न पठामः. तत्र एकमेव सूत्रं वयं पठामः. दूराधूते च इति एकं सूत्रं. तद् एकमेव सूत्रम् अत्र पर्याप्तं. यदि वयम् अग्रे गच्छामः तदानीम् अग्रे अन्यानि सूत्राणि वयम् अग्रे पठिष्यामः. 27 सूत्रेषु एकमेव सूत्रं वयम् इदानीम् अत्र पठामः. तत् सूत्रं दूराधूते च. अनेन सूत्रेण अप्लुतस्य प्लुतविधानं भवति इति ज्ञातव्यम्. अत्र पदत्रयं वर्तते. दूरात् होते अनन्तरं च. दूरात् इति पञ्चमी एकवचनान्तं, होते इति सप्तमी एकवचनान्तं, च इति अव्ययम्. अत्र अधिकारत्रयं प्रवर्तते. पदस्य पूर्वत्रासिद्धं वाक्यस्य टेः प्लुत उदात्तः इति. अत्र अवगमनार्थम् अत्र अधिकारसूत्रस्यापि एकवारं पठनम् आवश्यकं भवति. अत्र पदस्य इति साक्षात् ज्ञायते. यत्र पदं भवति तत्र किमपि कार्यं प्रवर्तते इति अर्थः. पूर्वत्रासिद्धम् इति वयं विस्तरेण वयं पूर्वस्यां कक्षायां दृष्टवन्तः. इदानीं वाक्यस्य टेः प्लुत उदात्तः एतत् सूत्रं नूतनं वर्तते अत्र. अतः इदानीं पदार्थ अवगमने अधिकारसूत्रेण सह वयं पठामः. अत्र वाक्यस्य इत्यनेन वाक्यमेव उच्यते. अत्र वाक्यं नाम प्रायशः तत्र अनेकानि पदानि भवितुम् अर्हन्ति इति अर्थः. रामः गच्छति इति एकं वाक्यं, परन्तु रामः इति एकं पदं, गच्छति इति एकं पदं. तद् सम्यक् अवगतम् इति मन्ये. अतः वाक्यस्य इत्यनेन एकं सम्पूर्णं वाक्यम् इति अत्र बोध्यते. तद्वदेव टेः इत्युक्ते टी संज्ञकस्य इति अर्थः. अत्र टी संज्ञामपि पूर्वं वयं दृष्टवन्तः. अचोन्त्यादि टी इति सूत्रं. तत्र संज्ञाविधानं सूत्रं, विधायकं सूत्रम् अचोन्त्यादि टी. कुत्र पठितवन्तः इति स्मर्यते वा इदानीम्? किञ्चिन् पररूपम् अपूर्वरूपसन्धि अस्तु. पदस्य अन्ते अच् सहित शिष्टं पदम् इति संज्ञा अस्तु. कुत्र पठितम् इति अर्थः कः इति न. अत्र एकं वार्तिकं पूर्वं वयं दृष्टवन्तः. शकन्द्वादिष्वपि पररूपं वाच्यम् इति स्मर्यते इति मन्ये. तत्र शकन्द्वादिष्वपि पररूपं वाच्यं तच्च टेः इति सम्पूर्णं वार्तिकं वर्तते. तत्र तच्च टेः इत्यत्र टी संज्ञा वर्तते इति कारणेन तत्र अचोन्त्यादि टी इति संज्ञासूत्रमपि तत्र वयं पठितवन्तः. अस्तु,
अतः अत्र टी संज्ञा कुत्र भवति? अत्र यत्किमपि शब्दरूपं भवतु तत्र अन्तिमः अच् वर्णः यः अस्ति तस्मात् आरभ्य अवशिष्टरूपं यदस्ति तत् टी संज्ञकं भवति इति ज्ञातम्। उदाहरणं राम इति अस्ति, तत्र अकारः अन्ते अस्ति, अत्र अकारः टी संज्ञकः। तद्वत् एव राजन् इति शब्दं स्वीकुर्मः चेत् तत्र अकारः नकारः, अत्र अन्तिमः अच् वर्णः अकारः, राजन् शब्दे अन्तिमः अच् वर्णः अकारः, अकारादारभ्य अवशिष्टं रूपम् इति चेत् अन् इति भवति, अकारः नकारः, अतः अन् इत्यस्य टी संज्ञा भवति। तद्वदेव मरुत् इत्यत्रापि उकारः अन्त्य अच् वर्णः, उकारादारभ्य अवशिष्टं रूपम् उकारः तकारः, अत्र उत् इति रूपं भवति, तद् उत् तत्र टी संज्ञकं भवति। एतद् वयं ज्ञातवन्तः। अत्र किम् उच्यते? वाक्यस्य अत्र वाक्यस्य इति षष्ठीरूपं, तत्र पुनः टेः इत्यत्र टी संज्ञकस्य, अत्र वाक्ये विद्यमानस्य टी संज्ञकस्य किं भवति? प्लुतः भवति। अत्र प्लुतः तदा उदातः, अत्र प्लुतः भवति तथा उदातः अपि भवति। अत्र प्लुतः इति स्वरभेदः, अत्र ह्रस्वः दीर्घः प्लुतः इति स्वरभेदः, पुनः उदातः इत्यत्रापि तदपि स्वरभेदः एव, अनुदातः उदातः स्वरितः इत्येव। अतः किम् उच्यते? वाक्यस्य अन्तिमः अच् वर्णः यः अस्ति सः अच् वर्णः प्लुतः भवति, तद्वदेव सः अच् वर्णः उदातः अपि भवति इति अत्र अर्थः। वाक्यस्य टेः प्लुतः उदातः, एतदेव तत्र अधिकारसूत्रं, वाक्यस्य टेः प्लुतः उदातः इति। इदानीम् अत्र अस्माकं सूत्रं पश्यामः, तत्र दूरात्, अत्र दूरतः, अत्र हूते इत्यत्र आह्वाने च, अत्र च इति अग्रे पश्यामः। अत्र किम् उच्यते? यदि दूरतः आह्वानं कुर्मः तदानीं यद् वाक्यम् अस्माभिः प्रयुज्यते तस्मिन् वाक्ये अन्त्यस्य अच् वर्णस्य प्लुतसंज्ञा, अच् वर्णस्य प्लुतत्वं भवति, इत्युक्ते अच् वर्णः प्लुतवर्णः भवति, तथा उदातवर्णः अपि भवति इति अत्र सम्पूर्ण सूत्रार्थः। अत्र लोके इदानीम् उदातस्वरभेदः न दृश्यते, अत्र स्वरभेदः न दृश्यते इति कारणेन उदातः इत्येतद् वयं त्यजामः, प्लुतः इत्येतदेकं वयं स्वीकुर्मः। अतः किम् उच्यते? यत्र यत्र यत्किमपि वाक्यं भवतु, यदि तत् वाक्यं दूरात् आह्वानार्थं प्रयुज्यते तस्मिन् वाक्ये विद्यमानस्य अन्तिम अच् वर्णस्य प्लुतत्वं भवति इति अस्य सूत्रस्य अर्थः। अत्र एकम् उदाहरणं पश्यामः। अत्र आगच्छ रामा इति वदामः चेत् तत्र यदि दूरात् आह्वानं कुर्मः आगच्छ रामा इति वदामः, तद्वदेव कृष्णा रामा, एवं तत्र आगच्छ रामा आगच्छ कृष्णा इति तत्र अन्तिमः, अत्र आगच्छ राम इति एतद् एकं वाक्यं, तस्मिन् वाक्ये टी संज्ञा कुत्र अस्ति? अकारस्य भवति, तस्य टी संज्ञायां विद्यमानस्य अच् वर्णस्य प्लुतत्वं भवति, तेन अत्र अकारस्य प्लुतत्वं भवति, तेन रामा कृष्णा इत्येवं भवति। अत्र सुहृत् इत्यत्र उदाहरणम्, इत्यत्र किं भवति? सुहृत् इत्यत्र टी संज्ञा उकार तथा अकार दकार उभयोः टी संज्ञा भवति, उत् इत्यस्य टी संज्ञा भवति, तत्र उकारस्य प्लुतत्वं भवति, तेन सुहृत् इति भवति। हे सुहृत्, आगच्छ सुहृत् इति भवति। पुनः राजन् इत्यत्रापि अन् इति टी संज्ञकं भवति, तत्र अकारः प्लुतः भवति, तेन आगच्छ राजान् इति भवति। अत्र रामा सुहृत् राजान् एवं तत्र प्रयोगः भवति। एतादृशमपि प्रयोगः भवति खलु। उदाहरणं रामा आगच्छ इत्यत्र तत्रापि प्लुतः भवति, तत्र रामा इति एकं पदम्, एकं वाक्यं, तद् पृथक्, अत्र रामा आगच्छ इति एकं वाक्यं न, तत्र वाक्यद्वयं भवति, रामा इति एकं वाक्यम्, आगच्छ इति एकं वाक्यम्। अतः प्रथमवाक्ये
तत्र अन्ते सम्बोधना विभक्त्यन्तं पदं वर्तते इति कारणेन तत्र विद्यमानस्य अच् वर्णस्य तत्र प्लुतत्वं भवति. अतः रामा आगच्छ, सुहृद् आगच्छ, राजान् आगच्छ एवं प्रयोगः. अस्तु, अग्रे दूरात् इति उक्तम् अस्ति. यदि वाक्यं दूरात् आह्वाने प्रयुज्यते तदानीमेव प्लुतसंज्ञा भवति. यदि कश्चन समीपे वर्तते, यदि तस्य कृते सम्बोधनारूपं प्रयुज्यते तदानीं प्लुतसंज्ञा न भवति. उदाहरणं, कश्चन समीपे एव अस्ति, आगच्छ राम इति वदामः. अत्र आगच्छ रामा इति न वदामः. यदि दूरे अस्ति तदानीम् आगच्छ रामा इति प्लुतसंज्ञा भवति तत्र. यदि सः समीपे अस्ति तदानीं तत्र प्लुतसंज्ञा न भवति, आगच्छ राम इति भवति. अत्र हूते अस्ति. अत्र हूते इत्येन आह्वाने इति अर्थः. तेन किम् उच्यते, यत्र सम्बोधनान्तं रूपं भवति वाक्यस्य अन्ते तत्र एव प्लुतसंज्ञा भवति. उदाहरणं, राम आगच्छ इत्येतद् वाक्यं यद्यपि दूरात् आह्वानार्थं प्रयुज्यते तथापि वाक्यस्य अन्ते सम्बोधनारूपं नास्ति. अतः तत्र प्लुतसंज्ञा न भवति. यदि तादृशं प्लुतसंज्ञा इष्यते तर्हि राम इति पृथक् वाक्यं भवति, आगच्छ इति पृथक् वाक्यं भवति. तत्र रामा आगच्छ इति वाक्यप्रयोगः शक्यते. परन्तु राम आगच्छति एकं वाक्यं यदा भवति तदानीं तत्र प्लुतसंज्ञा न भवति, यद्यपि दूरात् आह्वानं भवति. अतः राम आगच्छ इत्येव रूपं भवति. अत्र पुनः स्पष्टार्थं वदामि, अत्र यद्रूपं प्रयुक्तं तत्सर्वं प्रातिपदिकं न. अत्र सम्बोधना प्रथमा विभक्तिरूपमेव तत्र प्रयुज्यते. अत्र हे राम, हे रामौ, हे रामान् तद्रूपमेव अत्र प्रयुज्यते इति स्मर्तव्यम्. अस्तु, वयम् अग्रे चरामः. अत्र किमर्थम् एतत् सूत्रं वयम् इदानीं पठामः चेत्, यत् कुत्र प्लुतत्वं भवति इति ज्ञातुम् एतत् सूत्रम् आवश्यकं भवति. अतः अत्र रामशब्दे अकारस्य प्लुतत्वं भवति इति ज्ञातम् अस्माभिः. इदानीम् अग्रे वयं प्लुतप्रगृह्य आचनित्यम् इत्यनेन सूत्रेण किम् उच्यते, यत्र प्लुतसंज्ञकं रूपं वा प्रगृह्यसंज्ञकं रूपं वा अचिपरे भवति तदानीं तस्य प्रकृतिभावः भवति इति ज्ञातम्. अत्र इदानीं प्लुतसंज्ञा कुत्र भवति इति अस्माभिः दृष्टम्. इदानीं तत्र उदाहरणमपि एकं पश्यामः. अत्र रामा आगच्छ अथवा रामा आयाहि इत्यत्र प्लुत आकारः प्लस् दीर्घ आकारः वर्तते. इदानीम् अत्र प्लुत आकारः वर्तते इति कारणेन सः प्लुतः तत्र प्रकृतिभावेन तिष्ठति इति तत्र सः प्लुतः कुत्रापि सन्धिकार्येषु न प्रविशति. अतः तद् मूलरूपं यदस्ति दीर्घ अथवा प्लुत आकारः, सः आकारः तथैव तिष्ठति. अतः रामा आयाहि इत्यत्र सन्धिः नैव प्रवर्तते, यद्यपि तत्र संहिता अस्ति. तद्वदेव विष्णु अत्र इत्यत्रापि विष्णु इति तत्र विष्णु इत्यत्र ओकारस्य प्लुतत्वं भवति. पुनः तत्र विष्णु अत्र इति तत्र रूपं, पुनः तत्रापि प्रकृतिभावः भवति, सन्धिकार्यं न भवति. पुनः अन्यदेकम् उदाहरणम्, आगच्छ कृष्णा, अत्र गौश्चरति. अत्र आगच्छ कृष्णा, अत्र गौः चरति. अत्रापि कृष्णा इत्यत्र प्लुतः वर्तते, प्रकृतिभावः भवति. तेन तत्र प्लुत आकारस्य तथा ह्रस्वकारस्य च सवर्णदीर्घसन्धिः न भवति. अत्र एतत् स्पष्टम् इति मन्ये. इतोपि एकः विषयः अस्माभिः ज्ञातव्यः. अत्र दूरात् हूते च एतत् सूत्रं त्रिपाद्यां वर्तते. प्रायशः भवन्तः इदानीं स्मरन्ति इति मन्ये, सपादसप्ताध्यायी त्रिपादी इति. अत्र एतत् सूत्रं तु तथा 27 सूत्राणि च तत्र त्रिपाद्यां वर्तन्ते. अतः
तैः सूत्रैः विहितः प्लुतः सपादसप्ताध्यायां विद्यमानैः सूत्रैः न दृश्यते. अतः इत्यत्र इदानीं पश्यामः चेत् इको एनचि इत्यत्र इक् वर्ण इक् अथवा इक् प्रत्याहारः अथवा अच् प्रत्याहारः तत्र यः स्वरः वर्तते सः स्वरः प्लुतः भवितुं नार्हति. किमर्थमित्येत् प्लुतः त्रिपाद्यामेव भवति, सपादसप्ताध्यायां प्लुतः न भवति. अतः तदेकं तद्वतेव मूलरूपे कस्यापि शब्दस्य स्वरः न भवति. So in any shabda you cannot find any pluta shabda in the moola rupa. Plus pluta vidhanam tu tripadyameva bhavati. Tena kim jnayate ach sutrani athva ach sandhi vidayaka sutrani yaani santi tatra sarvatrapi pluta swaraha naiva bhavanti. यदि सवर्णदीर्घं स्वीकुर्मः चेत् तत्र अकार प्लस अकार इति स्वीकुर्मः चेत् तत्र कोऽपि अकारः तत्र प्लुतः भवितुं नार्हति. किमर्थं? प्लुतः त्रिपाद्यामेव भवति इति कारणम् एकम्. तदेकम्. अतः प्रायशः इदानीम् इको एनचि इत्यत्र इक् इत्यत्र अनुदित् सवर्णस्य च प्रत्ययः इत्यनेन इक् इत्यत्र सवर्णग्रहणं भवति. तत्र इक् इत्यत्र अकारः इकारः क्षम्यताम् इकारः उकारः ऋकारः लकारः. तत्र इकारं स्वीकुर्मः चेत् इकारेण सह सवर्णाः अपि गृह्यन्ते इति दृष्टं. तेन तत्र प्लुत ईकाराः अपि गृह्यन्ते एव, परन्तु तेन प्रयोजनं किमपि नास्ति. किमर्थमित्येत् कुत्रापि कस्मिन्नपि शब्दे तादृशः प्लुत ईकारः नैव दृश्यते मूलतः. प्रथमं यद्यपि प्लुत ईकारः भवति सः ईकारः सः प्लुतः त्रिपाद्यामेव भवति. यदि त्रिपाद्यां भवति सः ईकारः सपादसप्ताध्यायां विद्यमानैः सूत्रैः न दृश्यते इति कारणेन तत्र प्लुतविधानम् अथवा प्लुतकार्यमेव नैव भवति. अतः इको एनचि एङ्गः पदान् ददाति. अनन्तरं सर्वत्र यत्र यत्र एतावत्पर्यन्तं अच् सन्धि विधायकानि सूत्राणि पठितवन्तः तत्र सर्वत्र अपि यद्यपि प्लुतवर्णाः अनुदित् सवर्णस्य च प्रत्ययः इत्येन गृह्यन्ते तथापि तेन किमपि प्रयोजनं नास्ति इति तद् एकं स्मर्तव्यम्. इदानीम् अत्र आगच्छामः चेत् प्लुतप्रगृह्य अचिनित्यम् इत्यत्र प्लुतशब्दः वर्तते. तेन किं ज्ञायते? यदि प्लुतविधानं भवति तस्य प्लुतविधानस्य प्रकृतिभावः भवति, तेन सन्धिकार्यं न भवति इति उच्यते अनेन सूत्रेण. अत्र एतत् सूत्रं पश्यन्तु कुत्र अस्ति? षष्ठाध्याये अस्ति. एतत्तु सपादसप्ताध्यायां वर्तते. सपादसप्ताध्यायां अग्रे त्रिपाद्यां विधीयमानस्य अथवा विधीयमानायाः प्लुतसंज्ञायाः प्रयोगः सपादसप्ताध्यायां कृतः वर्तते. एतत् कथं भवति? अस्माभिः ज्ञातं त्रिपाद्यां यद्यद् उक्तं भवति तत्सर्वं सपादसप्ताद्य प्रति असिद्धं भवति. तेन प्लुतप्रगृह्य अचिनित्यम् इत्यत्र प्लुतशब्दः यः वर्तते सः शब्दः अपि असिद्धः एव. यतः एतत्तु नैव भवति एव खलु. यदि अग्रे एव प्लुतसंज्ञा भवति ततः पूर्वं प्लुतसंज्ञा नैव भवति इति चेत् तत्र प्लुतप्रगृह्य अचिनित्यम् इत्यत्र वर्तमानः प्लुतशब्दः व्यर्थः भवति खलु इति प्रश्नः आयाति. इदानीम् अत्र किम् उच्यते? अत्र प्लुतप्रगृह्य अचिनित्यम् इत्यत्र पृथक् तत्र पृथक्तया प्लुतः इति शब्दः उक्तः प्रथमं. द्वितीयं तु अयं प्लुतः अष्टाध्याय्याम् अन्यत्र कुत्रापि न भवति. केवलं त्रिपाद्यामेव प्लुतः भवति इति कारणेन अत्र आश्रयात् असिद्धत्वं नास्ति इति उच्यते. एकं चिन्तयन्तु, यदि प्लुतविधानं शास्त्रे सपादसप्ताध्यायमपि भवति
त्रिपाद्यामपि भवति इति चिन्तयन्तु। तदानीं यदि प्लुतप्रगृह्याचनित्यम् एतत् सूत्रं सपादशब्दाध्याय्यां भवति चेत् तत्र प्लुतशब्दः सपादशब्दाध्याय्यां विद्यमानैः प्लुतविधायकैः सूत्रैः यत् प्लुतविधानं भवति तस्यैव अत्र ग्रहणं भवति। परन्तु अत्र शास्त्रे कुत्रापि सपादसप्ताध्याय्यां प्लुतविधानं नास्ति। प्लुतविधानं तु केवलं त्रिपाद्यामेव अस्ति। अतः एतद् वयम् असिद्धत्वं पूर्वत्र सिद्धम् इत्येवम् असिद्धत्वं स्वीकुर्मः चेत् अत्र प्लुतशब्दस्य व्यर्थत्वं भवति। अतः अत्र एव आश्रयात् तत्र असिद्धत्वस्य असिद्धभावः न भवति। तेन अत्र पूर्वत्र सिद्धम् एतत् कार्यं न भवति अत्र। So here the पूर्वत्र सिद्धं does not work only for this सूत्रम्। परन्तु यदि अच् सूत्राणि अथवा अच् सन्धि सूत्राणि इको एनचि अथवा अकसवर्ण दीर्घः तत्र सर्वत्र पूर्वत्र सिद्धं प्रवर्तते अथवा इत्युक्ते अग्रे विद्यमानस्य प्लुत संज्ञकस्य दृश्यत्वं न भवति। परन्तु अत्र प्लुतप्रगृह्याचनित्यम् इत्यत्र असिद्धत्वं नास्ति। प्रायशः यदि अवगन्तुं न शक्यते अथवा क्लेशः अस्ति पुनः एकवारं मुद्रणं शृण्वन्तु अवगम्यते। परन्तु एतत्तु अस्माकं लघुसिद्धान्तकौमुद्याः स्तरे नापेक्षितं, ज्ञानार्थम् उक्तम् इदानीम्। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।